अन्नपूर्णा स्तोत्रम् नित्यानन्दकरी वराभयकरी सौन्दर्यरत्नाकरी निर्धूता प्रत्यक्षमाहेश्वरी प्रालेयाचलवंशपावनकरी काशीपुराधीश्वरी भिक्षान् देहि कृपावलम्बनकरी माता नपुरेश्वरी नानारत्नविचित्रभूषणकरी हेमाम्बराडम्बरी मुक्ताहार मानविलसद् वक् काश्मीरा काश्मीरागुरुवासितार्चितरी काशीपुराधीश्वरी दीक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी योगानन्दकरी ऋतुक्षय धर्मार्थनिष्ठाकरी चन्द्रार्कानलवासमानलहरी त्रैलोक्यरक्षाकरी सर्वेश्वर्यसमस्तवाञ्छनकरी काशीपुराधीश्वरी दिक्षान्तेहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी कैलासाचल कंदरालयकरी, गौरी उमाशङ्करि कौमारी निगमार्थ गोचरकरी, करि ओङ्कार बीजाक्षरी पाठ करि काशीपुराधीश्वरी भिक्षान् देहि कृपावलं बलकरी मातान्नपूर्णेश्वरी दृशादृश्यविभूतवाहनकरी ब्रह्माण्डभाण्डोदरी लीलानाटकसूत्रभेदनकरी विज्ञानदीपाङ्कुरी श्रीविश्वेशमनप्रसादनकरी काशीपुरादिश्वरी दीक्षान् देवी कृपावलम्बनकरी मातान्नपूर्णेश्वरी पूर्वी सर्वजनेश्वरी भगवती मातान्नपूर्णेश्वरी वेणीनीलसमानकुन्तलहरी नित्यान्नदाेश्वरी सर्वानन्दकरी सदाशुभकरी काशीपुराधीश्वरी दीक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी आदिक्शान्तिसमस्तवर्णनकरी समस्तवर्णनकरी काश्मीरा काश्मीरात्रिपुरेश्वरी त्रिनयनी नित्याङ्कुराशर्वरी कामातांशकरी जनोदयकरी काशीपुराधीश्वरी दीक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी देवी सर्वविचित्ररत्नरचिता दाक्षायणी सुन्दरी वामास्वादुपयोधरप्रियकरी सौभाग्यमाहेश्वरी भक्ताभीष्टकरी दशाशुभहरी काशीपुराधीश्वरी दीक्षान् देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी चन्द्रार्कादय कोटिकोटिसदृशा चन्द्राशुबिम्बाधरि चन्द्रार्काग्निसमानकुन्दलधरि चन्द्रार्कवर्णेश्वरी माला पुस्तकपाशसांकुशधरी काशीपुराधीश्वरी दीक्षान्देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी क्षत्रत्राणकरी महाभयकरी माता कृपासागरी साक्षान्मोक्षकरी सदाशिवकरी विश्वेश्वरी श्रीधरी दक्षाक्रन्दकरी निरामयकरी करी, निरामय करी काशीपुराधीश्वरी ीक्षान्देहि कृपावलम्बनकरी मातान्नपूर्णेश्वरी भगवति भवरोगात् पीडितं दुष्कृतोथात् सुतदुहितृकलत्रोपद्रवेणानियातं विलसदमृतदृष्ट्या वीक्षविभ्रान्तचित्तम् सकलभुवनमातस्ताहि मामो नमस्ते माहेश्वरी माश्रितकल्पवल्लिं अहं भवोच्चीलकरिं भवानीं क्षुधार्तजाया प्रणयाद्युपेत वामन्नपूर्णे शरणं प्रपद्ये दारिद्र्यदावानलदयमानं पायन्नपूर्णे गिरिराजकन्ये कृपाम्बुधौ मय मां त्वदीये त्वत्पादपद्मार्पितचेत्तवृत्तिम् अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थम् भिक्षां देहि च पार्वती माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वेदेशो भुवनत्रयं बान्धवा शिवभक्ताश्च स्वेदेशो भुवनत्रयम् इति श्रीमच्छङ्कराचार्यविरचितं श्रीमद् अन्नपूर्णास्तोत्रं सम्पूर्णम्